सर्वभूतानान्तामिहोपह्वये श्रियं स्वाहा मनसः काममापूर्तिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्री शयदायश स्वाहा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुरे मातरं पद्ममालिनीं स्वाहा आपस्वयं तस्मिखानि विक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुरे स्वाहा आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा आर्द्रां यत्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा तां महावः जातवेदो लक्ष्मीमृपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योश्वान् विन्दे पुरुषानहौ स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा